नमो नमः सद्भ्यः सुहृद्भ्यः सर्वेभ्यो भवद्भ्यः श्रोत्रेभ्यः। अद्य सिद्धान्तकौमुद्याः तिङन्तप्रकरण पाठे अष्टादशाधिकशततमः पाठः प्रारभ्यते। विगते पाठे उपसर्गस्यायतौ इति सूत्रस्य अर्थः कृतः। उदाहरणानि दत्तानि प्लायते पलायते निलयते दुलयते इत्यादीनि। तदनन्तरं प्रत्ययः इति पदे लत्व शङ्कायाः निवारणम् अपि कृतम्। यतो हि प्रत्ययः इति शब्दः इण धातोः निष्पन्नः न तु अय धातोः। इण गतौ इति धातोः अचि प्रत्यये अयः इति रूपं तत्र प्रति इति उपसर्गयोगे यणि प्रत्ययः इति रूपम्। अतः अय धातु परत्वाभावात् तत्र लत्वं न भवति, प्रत्ययः इति रूपं न भवति। अग्रे ग्रन्थे पंक्तिरस्ति सा व्याख्यातव्या। अय धातुम् एव अधिकृत्य शंका उत्थाप्यते। तस्याः समाधानम् आचार्येण ग्रन्थकृता वक्ष्यते। पंक्तिरस्ति अथ कथम् उदयति विततोर्ध्वरश्मिरज्जाविति माघः। एतावद् वाक्यं शङ्कापरम्। अग्रे समाधानमस्ति। शङ्का विद्यते यत् संस्कृत साहित्ये सुतरां प्रतिष्ठां प्राप्तः श्रीमान् माघकविः, कविश्रेष्ठ। तस्य विषये उक्तमस्ति माघे सन्ति त्रयो गुणाः। उपमा कालिदासस्य भारवेरर्थगौरवं दण्डिनः पदलालित्यं माघे सन्ति त्रयो गुणाः। तस्य माघ नामकस्य महाकवेः सुप्रसिद्धस्य काव्यस्य महाकाव्यस्य शिशुपालवधम् इत्याख्यस्य पद्यम् उद्ध्रियते। उदयति विततोर्ध्वरज्जौ इत्यादिना। सम्पूर्णं पद्यम् इत्थमस्ति। उदयति विततोर्ध्वरश्मिरज्जा वहिमरुचौ हिमधाम्नि याति चास्तम् वहति गिरिरयं विलम्बिघण्टा द्वय परिवारित वारणेन्द्र लीलाम्। पद्येऽस्मिन् रैवतक पर्वतस्य सूर्योदय काले शोभायाः वर्णनं विद्यते। पूर्वस्यां दिशि भगवान् भास्करः उदीयमानः अस्ति। पश्चिमायां दिशि निशानाथः चन्द्रः अस्तमयन् अस्ति। प्रातः कालीनाः सूर्यरश्मयः सम्पूर्णे रैवतकाख्ये पर्वते पतन्ति। तेन प्रतीयते, कविः उत्प्रेक्ष्यते यत् एवं भाति यत् सूर्यस्य रश्मिरूपाः याः रज्ज्वः ताभिः रज्जुभिः अयं रैवतक पर्वतः भगवता सूर्येण सह बद्धो वर्तते।
उदयति विततोर्ध्वरश्मिरज्जौ अहिमरुचौ। अहिमरुचि ही भगवान भास्करः। तस्य याः रश्मयः ताः रज्ज्वः। ताः रश्मयः वितताः सन्ति संपूर्णस्य पर्वतस्य उपरि। किंच ताः रश्मयः सूर्यतः आगच्छन्ति। अतः कवेः दृष्टौ एवं भाति यत् रश्मिरूप रज्जुभिः अयं पर्वतः सूर्येण सह बद्धः। किंच एकतः भगवान सूर्यः दृश्यते, अपरतः भगवान चंद्रोपि अस्तं गच्छन् दृश्यते। तो एवं भाति कभी पुनः उत्प्रेक्ष्यते यद गजेन्द्रः एकस्मिन् पार्श्वे एकया घंटया अपरस्मिन् पार्श्वे च अपरया घंटया परिवारितः यथा शोभते भ्राजते तथैव अस्य पर्वतकस्य घंटाद्वय परिवारित गजेन्द्रस्य इव शोभा संदृश्यते। अद्भुतं वर्णनम्, अद्भुता उत्प्रेक्षा वर्तते महाकवेः। तेन अस्य पद्यस्य घंटाद्वय इति पदेन अयं महाकविः जगति घंटामाघ इति नाम्ना प्रसिद्धिं लेभे। अत्र प्रश्नः कः? प्रश्नः अस्ति उदयति इति उदयत प्रातिपदिकस्य सप्तम्येकवचने रूपम्। इदं तिङन्तं पदं नास्ति, प्रथमायाः समानाधिकरण्याभावात्। अस्य समानाधिकरण्यं वर्तते विततोर्ध्वरश्मिरज्जौ अहिमरुचौ उदयति। अहिमरुचौ इत्यनेन सह समानाधिकरण्यम् अस्ति। अहिमरुचौ अर्थात् सूर्ये उदयति, उदयं प्राप्तवती सति। उदयति इत्यत्र का विभक्तिः अस्ति? सप्तम्येकवचनं। प्रातिपदिकम् अस्ति उदयत्। तत्र प्रश्नः अस्ति उद इति उपसर्गपूर्वकस्य अयधातोः उदयत् इति प्रातिपदिक रूपं लटः स्थाने शत्रादेशे कृते न सिद्ध्यति। कुतः? यतो हि अयधातुः अयम् अनुदात्तेत् आत्मनेपदी वर्तते। अतः अयधातोः विहितस्य लस्य स्थाने अप्रथमा समानाधिकरण्ये आत्मनेपद संज्ञकः शानजादेशः स्यात्। लटः शत्रिशान च वप्रथमा समानाधिकरणे इति सूत्रेण परस्मैपदिनः धातोः विहितस्यैव स्थाने लटः स्थाने शता आदेशो भवति। आत्मनेपदिनः धातोः विहितस्य लटः स्थाने तु शानज आदेशो भवति। यतो हि शानच आत्मनेपदं वर्तते। तङानावात्मनेपदम् इति सूत्रेण तङां प्रत्ययानां आनयोश्च शानच कानचौ अनयोः आत्मनेपद संज्ञा अस्ति। अनुदात्तेतः धातोः आत्मनेपद संज्ञकः आदेशो भवति। अतः उदपूर्वकात् अय धातोः आत्मनेपदिनः विहितस्य लटः स्थाने अनुदात्तेत्वात् शानजादेशे कृते किं रूपं भविष्यति? किं प्रातिपदिकं सिद्ध्यति? उदयमान आनेमुख इति मुगागमे। तस्य सप्तम्येकवचने किं रूपं भवितुम् अर्हति? उदयमाने। किन्तु कविना प्रयुक्तम् उदयति। अयं प्रयोगः कथम्? कविना उदयति इति प्रयोगः सप्तम्येकवचने कथं कृतः इति प्रश्नः अस्ति। अत्र
आत्मनेपदित्वात् शानजादेशेन भाव्यम उदयमाने इति प्रयोगेन भाव्यम न तु उदयति इति क्षत्रि प्रत्ययान्तस्य उदयत शब्दस्य सप्तम्यक वचने रूपम युक्तम इत्ययं प्रश्न प्रश्नः अवगतः। उदयति इत्यत्र लटः स्थाने परस्मैपद संज्ञकः शता आदेशः अस्ति। औचित्यं किम् अस्ति? अय धातुः आत्मनेपदी अस्ति, अतः लटः स्थाने शानजादेशः स्यात्। शानजादेशे किं रूपं स्यात्? उदयमान इति प्रातिपदिकम्। तस्य सप्तम्याम् एकवचने किं रूपं स्यात्? उदयमाने इति। तर्हि कविना उदयति इति प्रयोगः कथं कृतः इति प्रश्नः। अस्य प्रश्नस्य उत्तरं किम्? उत्तरं दीयते ग्रंथकृता इट किट कटि गतौ इत्यत्र प्रश्लिष्टस्य भविष्यति। उदयति इत्यत्र अय धातुः न उत्प्रेक्षणीयः। तर्हि कः धातुः? ई धातुः अस्ति। क्वास्ति ई धातुः? इट किट कटि गतौ इत्यत्र कटि इत्यत्र कटि ई एवं धातुओः प्रश्लेषः वर्तते। उक्तम् अस्ति पूर्वं पूर्वम् एव गतः अयं धातुः। तो प्रश्लिष्टः यः ई धातुः तस्य लटि रूपं भवति अयति अयतः अयन्ति। ई धातोः लटि लटः स्थाने तिपि कर्तरि शप इति शपि अनुबंध लोपे शपि परे धातोः इकारस्य एकारे गुणे एकारस्य अयादेशे अयति इति रूपं भवति। तस्यैव ई धातोः उद्पूर्वकस्य लटः स्थाने अप्रथमा सामानाधिकरण्ये शता प्रत्ययः आदेशो भवति। क्षत्रि प्रत्ययो भवति। स ई धातुस्तु परस्मैपदी वर्तते। आत्मनेपदी नास्ति, अनुदात्तेत नास्ति, ङित् नास्ति। अतः शेषात् कर्तरि परस्मैपदम् इत्यनेन परस्मैपदी अस्ति ई धातुः। तस्मात् ई धातुः विहितस्य लटः स्थाने क्षत्रि प्रत्यये आदेशे कृते तत्र क्षतरि अनुबंध लोपे अत इति अवशिष्यते। ई अत शतुः षित्वात् सार्वधातुक संज्ञायां तस्मिन् परे कर्तरि शप इति शपि कृते ई अ अत धातोः इकारस्य गुणे एकारे अयादेशे अतो गुणे इति पररूपे किं रूपं भवति? इयत् उद इति उपसर्ग योगे सम्मिलने उदयत्। उदयत् इति शब्दात् सप्तम्यक वचने रूपम् अस्ति उदयति। अवगतम्? उदयत् शब्दस्य रूपं भविष्यति उदयन् उदयन्तौ उदयन्तः उदयन्तम् उदयन्तौ उदयतः। सप्तम्यक वचने गौ उदयति। विततोर्ध्वरश्मि रज्जौ अहिमरुचौ उदयति। अहिमधाम्नि अस्तम याति। हिमधाम्नि चंद्रमसि अस्तम याति अस्तम गच्छति। प्रातः कालस्य वर्णनमिदम्। एकतः सूर्यः उदेति अपरतः चन्द्रः अस्तम याति। एतादृशम् एव वर्णनं वर्तते अभिज्ञान शाकुन्तले महाकवेः कालिदासस्य। स्मर्यते तत्पद्यं? स्मर्यते? तत्पद्यम् अस्ति। स्मृतौ झटिति नायाति एकतः आविर्भवति आविर्भवति लोकोस्त नियम्यते झटिति। इदानीं स्मृतिपथं तत्पद्यं नायातं तस्य भावः अयम् अस्ति। एकतः सूर्यः उदेति अपरतः
चंद्रः अस्तं गच्छति तेन अभ्यां ज्योतिर्भ्यां सूर्यचंद्राभ्यां लोको नियम्यत इवैष दशान्तरेषु अंतिमं चरणं वर्तते। अयं लोकः उपदिश्यते यत् सर्वस्य सर्वदा एकैव स्थितिः न भवति, कदाचित् कस्य उदयो भवति अभ्युन्नतिः भवति, तस्मिन्नेव काले अपरस्य अवनतिः अपि भवति। यात्येकतोष्टशिखरम् यात्येकतोष्टशिखरम् पतिरोषधीना मा विष्कृतोरुणपुरःसर एकतोर्कः तेजोद्वयस्य युगपत् व्यसनोदयाभ्याम् लोको नियम्यत इवैष दशान्तरेषु। दशान्तराणि भवन्ति, दशाः विपरिवर्तन्ते। यः पराम् उन्नतेः काष्ठां प्राप्तः सः अवनतो भवति, अयश्च अवनतः सः पुनः उन्नतिं याति इति तेजोद्वयस्य व्यसनोदयाभ्याम्। एकस्य तेजसः व्यसनम्, अपरस्य तेजसः उदयः, ताभ्याम् अयं लोकः शिक्ष्यते इति अस्य उत्तरस्य भावः। यद्वा इति वाक्येन समाधानान्तरम् अपि दीयते। यद्वा अनुदात्तत्वलक्षणम् आत्मनेपदम् अनित्यम् चक्षिङो ङित्करणाच् ज्ञापकात्। अग्रे अदादि प्रकरणे धातुः अस्ति चक्षिङ। अयं धातुः अनुदात्तेत वर्तते। चक्षिङ इत्यत्र यः इकारः सः अनुदात्तः, तस्य इत् संज्ञा अस्ति। अनुदात्तेत्वादेव तस्मात् धातोः आत्मनेपदे सिद्धे सति तत्र पुनः ङकारस्य इत् संज्ञा इत्संज्ञकस्य ङकारस्य पाठः किमर्थं कृतः? अनुदात्तेत्वादेव आत्मनेपदे सिद्धे सति तत्र ङकारोच्चारणं व्यर्थम् इति प्रश्नः। तस्य प्रश्नस्य उत्तरम् अस्ति यत् तत्र इत्संज्ञक ङकारोच्चारणं परिभाषा ज्ञापनार्थं स ङकारः एव व्यर्थः सन् ज्ञापयति। किं ज्ञापयति? अनुदात्तत्वलक्षणम् आत्मनेपदम् अनित्यम् इत्येषा परिभाषा अस्ति। अनुदात्तत्वं निमित्तीकृत्य यत् आत्मनेपदं विधीयते तत् प्रायः प्रवर्तते, किन्तु कुत्रचित् कदाचित् नापि प्रवर्तते। अनुदात्तत्वलक्षणम् आत्मनेपदं क्वचित् नापि भवति। अतएव स्फायन् इति आत्मनेपदिनः धातोः लटः स्थाने शत्रादेशे रूपं सिद्ध्यति। तो यदा अनुदात्तत्वलक्षणम् आत्मनेपदम् अनित्यं तदा अय धातुः अनुदात्तेत वर्तते। अनुदात्तेत्वात् स यद्यपि आत्मनेपदी अस्ति तथापि तस्य आत्मनेपदस्य अनित्यत्वात् आत्मनेपदाभावे परस्मैपदे अय धातोः अपि विहितस्य लटः स्थाने शानजादेशाभावे शत्रादेशे कृते उदयत इति प्रातिपदिकं सिद्ध्यति। तस्मात् सप्तम एकवचने उदयति इति रूपं भवितुम् अर्हति। एवं च समाधानद्वयं कृतम्। एकम् इण धातोः नहीं इट किट कटि गतौ इत्यत्र प्रश्लिष्टात् इ धातुः इण धातुस्तु अदादौ वर्तते। तस्य यः शप विकरणः स अधिप्रभृतिभ्यः शपः इति लुप्यते। अतः इण धातोः रूपं तु शत्रि प्रत्यय कृते यत् इति भवति, अयत् इति न भवति। शपि कृते एव धातोः गुणे अयादेशे अयत् इति रूपम्। तो प्रश्लिष्टस्य इ धातोः रूपम् अथवा अय धातोः अपि अनुदात्तत्वलक्षणस्य आत्मनेपदस्य अनित्यत्वात् कदाचित् अप्रवृत्तौ परस्मैपदे
उदयत इति रूपम भवितुम अर्हति। तस्यापि सप्तम एकवचनम इदम उदयति इति स्वीकर्तुं शक्यते। समाधानद्वयं कृतं ग्रंथकृता तत्र भवता आचार्येण श्री भट्टोजी दीक्षितेन। भवतु अत्रैव पाठविरामो विधेयः। ओम शांति शांति शांति।